शुक्लां भरतरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। व्यासौ वसिष्ठनप्तारं शक्तेः पौत्रमगल्मषं पराशरात्मजौ वन्दे शुकतातन्तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्माणशेषेण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत। श्रीयुधिष्ठिर उवाच इमेकं दैवतल्लोके क्यौवाप्येकं परायणं सुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवाः शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपन्मुच्यते जन्तुः जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवं अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च। अनादिनिधनौ विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमय्यो महत्तेजः परमय्यो महत्तपः परमय्यो महद्ब्रह्म परमय्यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानायो व्ययपिता। एतस् सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलययान्ति पुनरेव युगक्षये। तस्य लोकप्रदानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुः तथा देवः भगवान् देवकीसुतः। अमृतांशुद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य ओम् अस्य श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य। श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः
श्री महाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजं देवकी नंदन स्प्रष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मंत्रः शंखभृन्नन्दकी चक्रीति कीलकं शार्ङ्गदन्मागदाधर इत्यस्त्रं रथांगपाणिरक्षोभ्य इति नेत्रं रिसामासामगस्सामेति कवचम् आनंदं परब्रह्मेति योनिः ऋतुसुदर्शनः काल इति दिग्भन्तः श्री विश्वरूप इति ध्यानम् श्री महाविष्णु प्रीत्यर्थे सहस्रनाम पारायणे विनियोगः अथ ध्यानम् क्षीरोदन्वत् प्रदेशे शुचिमणि विलसत्सैकतेर्मौक्तिकानां माला क्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूष वर्षैः आनन्दीनः पुनीयादरिणलिनगदा शङ्खपाणिर्मुकुन्दः भोः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्र सूर्यौ च नेत्रे कर्णावाशा शिरोध्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्तञ्यस्य विश्वं सुरनरखगगो भोगिगन्धर्वदैत्यैः चित्रं रं रम्यते तन्त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिहृद्ध्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्सांकं कौस्तुभोद्भासितांगं पुण्योपेतं पुंडरीकायताक्षं विष्णुं वंदे सर्वलोकैकनाथं नमस्तमस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्कचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनम् अम्बुदश्यामम् आयताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ विश्वं विष्णुर्वषट्कारः भूतभव्यभवत्प्रभुः भूतकृद्भूततद्भावः भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगो विधानेत प्रधानपुरुषेश्वरः नारसिंहवपु श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्थाणुः भूतार्धिनिधिरौ व्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्ट स्थविष्टस्थविरो ध्रुवः
ಉಮನಿ ಹೇಳ ಅಗ್ರಾಹ್ಯ ಶಾಶ್ವತ ಕೃಷ್ಣ ಲೋಹಿತಾಕ್ಷ ಪ್ರತರ್ದನ ಪ್ರಭೂತ ಸ್ತ್ರಿಕ ಗುಬ್ಧಾಮ ಪವಿತ್ರಂ ಮಂಗಲಂ ಪರಂ ಈಶಾನ ಪ್ರಾಣದ ಪ್ರಾಣ ಜ್ಯೇಷ್ಠ ಶ್ರೇಷ್ಠ ಪ್ರಜಾಪತಿ ಹಿರಣ್ಯ ಗರ್ಭೋ ಭೂಗರ್ಭ ಮಾಧವೋ ಮಧುಸೂದನ ಈಶ್ವರೋ ವಿಕ್ರಮೀ ಧನ್ವೀ ಮೇಧಾವೀ ವಿಕ್ರಮ ಕ್ರಮ ಅನುತ್ತಮೋ ದುರಾದರ್ಶ ಕೃತಜ್ಞ ಕೃತಿರಾತ್ಮವಾನ್ ಸುರೇಶ ಶರಣಂ ಶರ್ಮ ವಿಶ್ವರೇತಾ ಪ್ರಜಾಭವ ಅಹ ಸಂವತ್ಸರೋ ವ್ಯಾಲ ಪ್ರತ್ಯಯ ಸರ್ವದರ್ಶನ ಅಜಃ ಸರ್ವೇಶ್ವರ ಸಿದ್ಧ ಸಿದ್ಧ ಸಿದ್ಧಿಸ್ ಸಿದ್ಧ ಸಿದ್ಧಿ ಸರ್ವಾದಿರಚ್ಯುತ ವೃಷಾ ಕಪಿರಮೇಯಾತ್ಮ ಸರ್ವಯೋಗ ವಿನಿಸೃತ ವಸುರ್ವಸುಮನ ಸತ್ಯ ಸಮಾತ್ಮ ಸಂಮಿತ ಸಮಃ ಅಮೋಘ ಪುಂಡರೀಕಾಕ್ಷ ವೃಷಕರ್ಮ ವೃಷಾಕೃತಿ ರುದ್ರೋ ಬಹುಶಿರಾ ಬಭ್ರೂ ವಿಶ್ವಯೋ ನಿಶುಚಿಶ್ರವಾಹ ಅಮೃತ ಶಾಶ್ವತ ಸ್ಥಾಣು ವರಾರೋಹೋ ಮಹಾತಪಾಹ ಸರ್ವಕ ಸರ್ವವಿದ್ಭಾನುಃ ವಿಕ್ಷ ವಿಶ್ವಕ್ಸೇನೋ ಜನಾರ್ದನಃ ವೇದೋ ವೇದವಿದವ್ಯಂಗಃ ವೇದಾಂಗೋ ವೇದವಿತ್ಕವಿಃ ಲೋಕಾಧ್ಯಕ್ಷಃ ಸುರಾಧ್ಯಕ್ಷಃ ಧರ್ಮಾಧ್ಯಕ್ಷಃ ಕೃತಾಕೃತಃ ಚತುರಾತ್ಮಾ ಚತುರ್ವ್ಯೂಹಃ ಚತುರ್ಧಂಷ್ಟ್ರಶ್ಚತುರ್ಭುಜಃ ಬ್ರಾಜಿಷ್ಣುರ್ಭೋಜನಂ ಭೋಕ್ತಾ ಸಹಿಷ್ಣುರ್ಜಗದಾದಿಜಃ ಅನಘೋ ವಿಜಯೋ ಜೇತಾ ವಿಶ್ವಯೋನಿಃ ಪುನರ್ವಸುಃ ಉಪೇಂದ್ರೋ ವಾಮನಃ ಪ್ರಾಂಶುಃ ಅಮೋಘಃ ಶುಚಿರೂರ್ಜಿತಃ ಅತೀಂದ್ರಃ ಸಂಗ್ರಹಃ ಸರ್ಗೋ ಧೃತಾತ್ಮಾ ನಿಯಮೋ ಯಮಃ ವೇದ್ಯೋ ವೈದ್ಯಃ ಸದಾ ಯೋಗೀ ವೀರಃ ಮಾಧವೋ ಮಧುಃ ಅತೀಂದ್ರಿಯೋ ಮಹಾಮಾಯೋ ಮಹೋತ್ಸಾಹೋ ಮಹಾಬಲಃ ಮಹಾಬುದ್ಧಿರ್ಮಹಾವೀರ್ಯಃ ಮಹಾಶಕ್ತಿರ್ಮಹಾದ್ಯುತಿಃ ಅನಿರ್ದೇಶ್ಯ ವಪುಃ ಶ್ರೀಮಾನ್ ಅಮೇಯಾತ್ಮ ಮಹಾದ್ರಿದೃತ್ ಮಹೇಶ್ವಾಸೋ ಮಹೀಭರ್ತಾ ಶ್ರೀನಿವಾಸ ಸತಾಂಗತಿಃ ಅನಿರುದ್ಧ ಸುರಾನಂದಃ ಗೋವಿಂದೋ ಗೋವಿತಾಂಪತಿಃ ಮರೀಚಿರ್ದಮನೋಹಂಸಃ ಸುಪರ್ಣೋ ಭುಜಗೋತ್ತಮಃ ಹಿರಣ್ಯನಾಭಃ ಸುತಪಾಃ ಪದ್ಮನಾಭಃ ಪ್ರಜಾಪತಿಃ ಅಮೃತ್ಯುಃ ಸರ್ವಧೃಕ್ಸಿಂಹಃ ಸಂಧಾತಾ ಸಂಧಿಮಾನ್ ಸ್ಥಿರಃ ಅಜೋ ದುರ್ಮರ್ಶನಃ ಶಾಸ್ತಾ ವಿಶ್ರುತಾತ್ಮಾ ಸರಾರಿಹ ಗುರುರ್ಗುರುತಮೋ ಧಾಮ ಸತ್ಯಃ ಸತ್ಯಪರಾಕ್ರಮಃ ನಿಮಿಷೋ ನಿಮಿಷಸ್ರಗ್ವೀ ವಾಚಸ್ಪತಿರುದಾರಧೀಃ ಅಗ್ರನೀರ್ಗ್ರಾಮಣೀ ಶ್ರೀಮಾನ್ ನ್ಯಾಯೋ ನೇತಾ ಸಮೀರಣಃ ಸಹಸ್ರಮೂರ್ಧಾ ವಿಶ್ವಾತ್ಮಾ ಸಹಸ್ರಾಕ್ಷ ಸಹಸ್ರಪಾತ್ ಆವರ್ತನೋ ನಿವೃತ್ತಾತ್ಮಾ ಸಂವೃತ ಸಂಪ್ರಮರ್ದನಃ ಅಹ ಸಂವರ್ತಕೋ ವನ್ಹಿಃ ಅನಿಲೋ ಧರಣೀಧರಃ ಸುಪ್ರಸಾದಃ ಪ್ರಸನ್ನಾತ್ಮಾ ವಿಶ್ವಧೃಕ್ ವಿಶ್ವಭುಕ್ ವಿಭುಃ ಸತ್ಕರ್ತಾ ಸತ್ಕೃತಃ ಸಾಧುಃ ಜನ್ಹುರ್ ನಾರಾಯಣೋ ನರಃ ಅಸಂಖ್ಯೇಯೋ ಪ್ರಮೇಯಾತ್ಮಾ ವಿಶಿಷ್ಟ ಶಿಷ್ಟ ಪೃಚ್ಛುಚಿಃ ಸಿದ್ಧಾರ್ಥ ಸಿದ್ಧ ಸಂಕಲ್ಪಃ ಸಿದ್ಧಿದಃ ಸಿದ್ಧಿ ಸಾಧನಃ ವೃಷಾಹಿ ವೃಷಭೋ ವಿಷ್ಣುಃ ವೃಷಪರ್ವಾ ವೃಷೋದರಃ
वर्धनो वर्धमानश्च विविक्त श्रुति सागरः सुभुजो दुर्धरो मामि महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः क्षितिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः वृत्तस्पष्टाक्षरो मन्त्रः चन्द्रांशोद्भास्करद्युतिः अमृतां शुद्धवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विष्णुश्चिष्टेश्च शिखण्डीनौशो वृषः क्रोधः क्रोधकृत्कोर्ता विश्वबाहुर्महीधरः अच्युतप्रतितप्राणः प्राणदो वासुवानुजः अपानिधिनरस्थानम् अप्रमर्त प्रतिष्ठितः स्कन्दस्कन्दररोधुर्यो वरदो वायुवाहनः वासुदेवो बृहद्देवो आदिदेव पुनर्जनः अचक्षारनस्थारः सूरसौरजनेश्वरः अनकूलसतावर्त पद्मी पद्मनिवेक्षणः पद्मनाभो रवीन्द्राक्ष पद्मगर्भसरभृत महिर्विद्धो वृद्धात्मा माक्षो गर्भध्वजः अतुलशरवो भीम संयज्ञ हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीं वांसमितिञ्जयः वृक्षरो रोगितो मार्गः केदुर्दामोदरः सहः महीधरो महाभागः वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विगत्था गगनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानतो ध्रुवः परतिः परमस्पष्टः दुष्टः पुष्टश्वभेक्षणः रामो विरामो विरतः मार्गो नेयो नयो नयः वीरशक्तिमदां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृदुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरदोक्षजः ऋतुसुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः सौवस्थरो दक्षः विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अथो नथो महाघोषः महाभोगो महाधनः अनिर्विन्नस्थविष्ठो भूः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री शमः क्षामः समीहनः यज्ञयजो महेश्यज क्रतुः सत्रं सदाङ्गधिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखतः सुकृत् मनोहरो जिदक्रोधः वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वस्ति रत्नगर्भो धनेश्वरः
धर्म घुप धर्म कृत धर्मी सद सक्षरम अक्षरम अभिज्ञादो सहस्रांशुः विधाता कृत लक्षण गपस्थिनी मिस्थत्वस्थः सिंहो भूतमगेश्वरः आदिदेवो महादेवः देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभुद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमः पुरुसत्तमः विनयो जयः सत्यसन्धः दाशार्हः सात्वताम्पतिः जीवो विनयता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महाहर्स्वभाव्यः जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतघ्नो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्कृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनः गुप्तश्चक्रकदागदाधरः वेदास्वाङ्घोज्जितकृष्णः दृढस्सङ्कर्षणोच्युदः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुः दारुणो द्रविणप्रदः त्रिवस्पृक् सर्वदृक्व्यासः वाचस्पतिरयो निजः त्रिसामा सामगस्सामा निर्वाणं भेषजं भिषक् सन्न्यासकृच्छमश्शान्तः निष्ठा शान्तिः परायणं शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिश्रीमतौ वरः श्रीदश्रीषश्रीनिवासः श्रीनिधिश्रीविभावनः श्रीधरश्रीकरश्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दः नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतश्चक्षुः अनीशश्चाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकशोकनाशनः अर्चिष्मानर्चितकुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः कालनेमिनिहावीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशव केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्यवपुर्विष्णुः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मब्रह्मविवर्तनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणः
प्रियः महाक्रमो महाकर्मा महातेजामहोरगः महाक्रतुर्महायज्ज्वा महायज्ञो महाहविः सव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूर इता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरः वसुरेतावसुप्रदः वसुप्रदो वासुदेवः वसुर्वसुमनाहविः सद्गदिस्सत्कृतिस्सत्ता सद्भूतिस्सत्परायणः शूरसेनो यदश्रेष्ठः सन्निवासस्सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पहा दर्पदो दृप्तः दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एको नैकः सः कः किम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथः माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गः वराङ्गस्वर्णनान्दकी वीरः विषमशून्यः धृताशीरचलश्चदः अमानिमानदो मान्यः लोकस्वामी त्रिलोकधृक सुमेधामेधजो धन्यः सत्यमेधाधराधरः तजो वृषो द्युतिधरः सर्वशास्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रह नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुः चतुर्विव्यश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् सामवर्तो निवृत्तात्मा दुर्जयो दुरितक्रमः दुर्लभो दुर्गमो दुर्गः दुरावासो दुरारिः शुभाङ्गलोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरसुन्दः रत्ननाभः सुलोचनः अर्गो वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तः महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुवृतः सिद्धः शत्रुजिच्छत्रुतापनः न क्रोधो दुम्बरोश्वत्थः चाणूरान्ध्रनिषूदनः सहस्रार्जिः सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यः भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलः गुणबृह्निर्गुणोर्महान् अदृतस्वदृतः प्राग्रंशो वंशवर्धनः पारभृत्कथितो यो हि शः सर्वकामदः
आसमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदः दण्डो दमयिदा दमः अपराजितः सर्वसहः नियन्ता नियमो यमः सत्यवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुजिर्हुदबुक् विभुः रविर्विरोचन सूर्यः सविता रविलोचनः अनन्तो हुदबुक् भोक्ता सुहदनैकचोग्रजः अनिर्विन्नर् सदा महर्षि लोकाधिष्ठान मद्भुतः सनासनादनतमः कबिल कबिरव्ययः स्वस्ति दस्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दर्शिनः अरौद्रकुण्डली चक्री विक्रमयूर्जित शासनः शब्दादि दिगशब्दसह शिशिरशर्वरीकरः अक्रूरपेशलो दक्षः दक्षिणः शमिनाम्बरः विदुत्तमात् वीदभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननशनः वीरः रक्षणसन्दो जीवनपर्यवस्थितः अनन्तरूपो नन्दश्रीः जिदमन्युर्भयापहः चतुरक्षरो गभीरात्मा विदिशो व्याधिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्म जन्मादिः भीमो भीमपराक्रमः आधारनिलयो धादा पुष्पहास प्रजाकरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवपणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृत्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनिःस्वयञ्जातः वैखानः सामगायनः देवकीनन्दनस्रष्टा क्षितीशः पापनाशनः शङ्खभृन्नन्दकीचक्री शार्ङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति वनमाली गतिशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु वनमाली गतिशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु वनमाली गतिशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति भीष्म उवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम्
यदम शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तगो ब्राह्मण स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्ध स्यात् शूद्र सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेय प्राप्नोत्यनुत्तमम् न भयं क्वचिताप्नोति वीर्यं तेजश्च विन्दति भवत्य रोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भवान् मुच्येत भीतस्तु मुच्येतापन्न आपदग दुर्गान् यति तरत्याशु पुरुष पुरुषोत्तमं स्तुवन् नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यः वासुदेव परायणः सर्व पाप विशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानां अशुभौ विन्द्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्म सुख शांति श्रीधृति स्मृति कीर्तिभिः न क्रोधो न च वात्मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमे व्यौस्य चन्द्रार्क नक्षत्र कन्दिशो भूर्महोदतिः वासुदेवस्य वीर्येण विदृधानि महात्मनः ससुरासुर गन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनो बुद्धिः सत्त्वं तेजो बलं धृतिः सर्वगामानामाचारः प्रथमं परिकल्पते आचारप्रदवो धर्मः धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमञ्चेतं जगन्नारायणोद्भवं योगो ज्ञानं तथा विद्याशिल्पादिकर्म च वेदशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथक् भूतान्येकशः तृतान् लोकान् व्याभूतात्मा भुङ्गते विश्वभुक्मयः शिवं स्तवं भगवतः विष्णुर्व्यासेन कीर्तितं पठेद्यैश्चेत् पुरुषः श्रेयप्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुर्मव्ययं भजन्ति ये पुष्कराक्षं नते यान्ति पराभवम् ॐ नम इति अर्जुन उवाच पद्मपत्र विशालाक्षा पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां त्राता भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः
स्तुत एव न संशय उन्नम इति व्यासोवाच वासनात् वासुदेवस्य वासिनं वासितन्ते जगत्त्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ओन्नम इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रगम् पठ्यथे पण्डितैर्नित्यम् श्रोतुमिच्छाम्यहम् प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम नाम वरानन ॐ नमः इति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमः ॐ नमः इति सञ्जय उवाच यत्र योगेश्वर कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवार्नीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे आर्ता विषन्नाः शिथिलाश्च भीताः कोरेषु च व्यातिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्त दुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत्यत् सकलं परस्मै नारायणायेदि समर्पयामि इति श्रीविष्णुसहस्रनामस्तोत्रं सम्पूर्णम्।